భగవత్యై పద్మసుందర్యై నమో నమః. శుభోదయం. చక్కని శుభకృనామ సంవత్సరం, దక్షిణాయనం, హేమంత ఋతు, పుష్యమాసంలో అదిగో చక్కని స్వరూప స్వభావాలతో ప్రకటమానమైనటువంటి మాతృమూర్తి తిరుచుకనూరు అగ్రహారం అందమైనటువంటి కళ్యాణ మంటపం నుంచి ఋతువుకు యుక్తమైనటువంటి విధానంతో చక్కగా పూచినటువంటి పువ్వులు పసుపు పచ్చని వర్ణంతో పరిమళభరితమైనటువంటి తమ సౌభాగ్యాన్ని సౌభాగ్యలక్ష్మి అయినటువంటి ఆ మహాలక్ష్మీదేవికి తమ ఉపాయనంగా సమర్పిస్తూ అమ్మవారి యొక్క అలంకారాలలో భాగధేయాన్ని పొంది గొప్పదైన సంతోషాన్ని భక్తులకు ఆ పుష్పాలు కలిగిస్తూ ఉండగా అదిగో స్వామివారు అంగరంగ వైభోగంగా నవోఢ అయినటువంటి కన్యామణిని స్వీకరించడానికి సన్నద్ధమైనటువంటి ఆనంద నిలయుడు సప్తగిరి సార్వభౌముడు అదిగో కీర్తి కిరీటం ప్రకాశిస్తూ ఉండగా కీర్తి ముఖం స్వయంగా అత్యంత పవిత్రమైనటువంటి విశేషాలతో కూడినటువంటి ఆ దర్భ పవిత్ర విశేషాలతో కూడినటువంటి విషయాలతో పాంచరాత్ర ఆగమ విశేషం సెలవిస్తున్నటువంటి విధానాన్ని అనుసరించి కైంకర్యపరులు ఆ అమ్మవారి యొక్క తిరు కళ్యాణ విశేషాన్ని ఆరంభిస్తుండగా అదిగో వేదమంత్ర విశేషాలతో అమ్మవారు ఆరంభించుకుంటున్నారు తమ కళ్యాణ కార్యాన్ని. దర్శించి వారి అనుగ్రహం పొందుదాం. పద్మావతీ రమణ గోవింద గోవింద. తేన దివ్యేన బ్రహ్మణా ఇదం బ్రహ్మ పుణీమహే యః పావమానేరథ్యేతి ఋషిభిः సంహృతకం రసం సర్వకం సపూతమస్నాతి పతితం మాతరిష్వనా పావమానేర్యో అధ్యేతి ఋషిభిः సంహృతకం రసం తస్మై సరస్వతీ దుహే క్షీరకం సర్పిర్మధూదకం పావమానే స్వస్తిగనీః సుదుఘాహి పయస్వతీః ఋషిభిः సంభృతో రసః బ్రాహ్మణేష్వమృతకం హితం పావమానేత్య సంతు నః ఇమం లోకమథో అముం కామాన్ సమర్థయంతు నః దేవైः సమాభృతాః పావమానే స్వస్తిగనీః సుదుఘాహి ఘృతశ్చ్యుతః ఋషిభిः సంభృతో రసః బ్రాహ్మణేష్వమృతకం హితం येन देवाः पवित्रेण आत्मानं पुनदे सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो भजं भूतं ब्रह्म पुनीमहे इन्द्रस्तु नीति सहमा पुनातु सोमस्वस्या वरुणः समीच्या यमो राजा प्रमृणाभिः पुनातु मा जातवेदामोर्यकिञ्चा पुनातु भूर्भुवः सुवः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतके दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ओम शांति शांति शांति.
वज्रः श्रीवात्रघ्नः तनोपा इति तनोपाहनः प्रतिस्पशगिति प्रतिस्पशः यः नः पुरस्ताः ते दक्षिणतः पश्चात् उत्तरतगित्युत्तरतः घायुरित्यघायुः भिजासतीत्यभिजासति एवं सः अस्मानं रक्षतु देवासुरा इति देवासुराः संयत्ताः आसन्नेते असुराः दिग्भगिरिदिग्भ्यः येति अबाधन्ता तान् देवाः इष्वा चावज्ञेन च अपेति अनुदन्ता गते वज्रिणीः उपादधातीत्युपादधाति इष्वाः च एवाडते वज्रेण च यजमानः भ्रातृव्यान् अपेति नुदतेः जिक्षु उपेति दधाति देवपुरा इति देवापुराः एव एताः तनोपानि इति तनोपानिः परीति ऊहतेः अग्ना विष्णो इत्यग्नाः विष्णोः सजोषसेति सजोषसा यमाः वर्धन्तो वाहिङ्गिरः जुम्नैः वाजेभिः एति कथं ब्रह्मवाजिनगति ब्रह्मवाजिनः वदन्ति गतेन देवताजी जिह्वति अथ किं देवत्येति किं देवत्या वसोः धारा इति अग्निः वधूहरस्य एषा धारा विष्णोः वसुहोदस्य एषा धारा आग्ना विष्णव्येत्या अग्ना विष्णव्या चा वसोः धाराहं जुहोति भागधेयेनेति भागाधेयेन एवाजेनोः समिति अर्थगति असोगति एताम् एव आहुतिमित्याहुतिः आगतनवती मित्यागतनावतीं करोति यत्कामगति यते कामः येनाहं जुहोति तत् एव अवेति रुन्धेः रुद्रः वै एषः गते अग्निः तस्य एते गति धनवोः घोरा अन्या शिवा अन्या गते शतरुद्रीयमिति शतरुद्रीयं जुहोति या एव अस्या घोरा तनोः तां तेन समगति यत् वसोः धाराहं जुहोति या एव अस्या शिवा तनोः तां तेन प्रीणाति यः वै वसोः धाराजी प्रतिष्ठामिति प्रतिष्ठां वेद तिथीति एव तिष्ठति गत आज्ञः उच्छिष्येते च्युतोशिष्येत तस्मिन् ब्रह्मोदनमिति ब्रह्माभोजनं भजेते तं ब्राह्मणाः चत्वारः प्रेति अस्नियुः एषः वै अग्निः वैश्वानरः इति ब्राह्मणः एषा खलु वै अग्नेः प्रियातनोः इति वैश्वानरः प्रजायाहम् एव येनाहं तनुवाहं वदीति स्थापि गतिर्दस्सः धेनोः सज्जातेताभिः एवागजमानः अमुष्मिन् लोके अग्निं दुहे चित्तेः जुहोमि मनसा कृतेनागिति आहादाभ्या वै नाम एषा आहुतिरित्याहुतिः वैश्वकर्मणीति वैश्वाकर्मणि नाजेनं चित्यानं भ्रातृव्यः दप्नोति अथो गति देवता आह एव वेति रुन्धेः अग्नेः ताम् आज्ञा इति पञ्चा जुहोति पञ्चा आहुत्येत्याहुत्याः यज्ञां मुखमिति यज्ञां मुखम् एति रभतेः सप्तातेः अग्नेः समिधगिति संविधः सप्ताजिह्वाः इति आहाहोत्राः एव अवेति रुन्धेः अग्निः देवेभ्यः अपेति अक्रामते भागधेयमिति भागाधेयम् इच्छमानः तस्मै एतदे भागधेयमिति भागाधेयं प्रेति अगच्छन् एतदे वै अग्निः एतदे वै अग्नेः अग्निहोत्रमित्यग्निहोत्रम् एतदिहि खलु वै एषः जातः यदिः सर्वः जितः जाता एव अस्मैः अन्नः अपीति दधाति सः येनं प्रीतः प्रीणाति वशीजान् भवति ब्रह्मवाजिनगिति ब्रह्मवाजिनः वदन्ति यत् एषः कालः पत्यगिति कालः पत्यः गते अथ कस्मात् वनीयः इति असौ आदित्यः इति ब्रूयात् एतस्मिन् सर्वाभ्यः देवताभ्यः जुह्वति यः एवं विद्वान्
अग्निं चिनुदे साक्षादिति साक्षात् देवा देवताः रुध्नोति अग्नेः ऋत्विन्नेकटसा इमम् अर्पया इन्द्रावतीमिति इन्द्रावतीम् अपचितिमित्यपचितिं विहायति विहायं मूर्धा परमेक्षी सुवर्चा इति सुवर्चाः समानानाः उत्तमश्लोकैत्युत्तमः श्लोकः अस्तु भद्रं पश्यन्तः उपेति सेतुः अग्रे तमः दीक्षा हृदयः सुवर्विद इति सुवः विदः ततः क्षत्रं बलं ओजः च जातं ददे अस्मै देवाः अभिसमिति नमन्तो धाता विधातेति विधाता परमा उत संसृगति संसृगे प्रजापतिरिति प्रजापतिः परमेष्ठी विराजेति विराजा सोमाः छन्दाकुंसि निविद इति निविदः आहो यदस्मै राष्ट्रम् अभिसमिति नमः अभ्यावर्तध्वमित्यभि आवर्तध्वौ माहायेति इता साकम् अयं शास्ता अधिपतिरित्यधिपतिः महास्तु अस्याभिज्ञानमिति विज्ञानः अनोसमितिरभध्वम् इमं पश्चात् अन्विति दिवासा सर्वे राष्ट्रभृत इति राष्ट्रभृतः एताः वेदि दधाति एषा वै अग्नेः जितिः राष्ट्रभृति राष्ट्रभृतया एव अस्मिन् राष्ट्र ददाति राष्ट्रम् एव भवति अस्मात् राष्ट्रं भृगुंसतेः यथा वै पुत्रः जातः मृगते एवं मयि एषः म्रियते यस्य अग्निः मुख्यः उद्वायतीत्युतो वायति यत् निर्मन्थ्यमिति निमन्थ्यं कुर्यात् वीति छिन्द्यात् भ्रातृव्यम् अस्मै जनयेत् सा एव पुनः परीक्षयति परीक्षः स्वात् एव येनं योनेः जनयति न अस्मै भ्रातृव्यं जनकति तमः वै एतां गृह्णाति यस्य अग्निः मुख्यः उद्वायतीत्युत वागति मृत्युः तमः कृष्णं वासः कृष्णाधेनुः दक्षिणा तमसा एव तमः मृत्युम् अपेति हते हिरण्यं ददाति ज्योतिः वै हिरण्यं ज्योतिषा एव तमः अपेति हतेः अथो इति तेजः वै हिरण्यं तेजः एव आत्मन् धत्ते सुवः न घर्मः स्वाहा सुवः न अर्कः स्वाहा सुवः न शुक्रः स्वाहा स्वरः न ज्योतिः स्वाहा सुवः न सूर्यः स्वाहा अर्कः वै एषः यत् अग्निः असौ आदित्यः अश्वमेधगित्य स्वामेधः यत् एताः आहुतिरित्याहुतिः ज्योति अर्काश्वमेधयोरित्यर्क अश्वमेधयो एव ज्योतिगुंषि समिति दधाति एषः हातो वै अर्काश्वमेधीत्यर्क अश्वमेधी यस्य एतत् अग्नौ क्रियते आपः वै इदाम् अग्रे सलिलम् आसीत् सा एतां प्रजापतिरिति प्रजापतिः प्रथमां चितिम् अवश्यते ताम् उपेति अधत्ता तत् इयाम् अभवत् विश्वकर्मेति विश्वकर्मा अब्रवीत् उपेति त्वा आयेति अयानि इति न इह लोकः अस्ति इति अब्रवीत् सः एतां द्वितीयाम् अवश्यते तामुपेति अधत्ता तत् अन्तरिक्षम् अभवत् सः यज्ञः प्रजापतिरिति प्रजापतिः अब्रवीत् उपेति वा एति अयाम इति इह लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणम् ब्रवीत् उपेति त्वा आयेति अयानि इति केन मा उपैष्यसीत्युपैष्यसि इति दिश्याभिः इति अब्रवीत् तां दिश्याभिः उपैत्युपैते ताः उपेति अधत्ता ताः दिशाः अभवन् सः परमेष्ठी प्रजापतिमिति प्रजापतिम् अब्रवीत्
अब्रवीत् उवेति त्वाहायेति अयानि इति नायः लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उवेति वाम्येति अयानि इति नायः लोकः अस्ति इति अब्रूताहं सः परमे इदां तृतीयां चितिम् अब्रवीत् ता उपेति अधत्ता तद् असौ अभवत् सः आदित्यः प्रजापतिः अब्रवीत् उवेति त्वाहायेति अयानि इति नायः लोकः अस्ति इति अब्रवीत् सः विश्वकर्माणमिति विश्वकर्माणं च यज्ञं च अब्रवीत् उवेति वाम्येति अयानि इति नायः लोकः अस्ति इति अब्रूता सः परमेष्ठिनौ अब्रवीत् उवेति त्वाहायेति अयानि इति केन मा उपैष्यसि चुपैष्यसि इति लोकं प्रणयेति लोकं प्रणया इति अब्रवीत् तं लोकं प्रणयेति लोकं प्रणया उपैदित्युपैत् तस्मात् अयातयाम्नीत्ययातयाम्नि लोकं प्रणेति लोकं प्रणायातयामेत्ययातयामः हि असौ आदित्यः अब्रुवन्ने उपेति वहायेति अयामा इति केन नः उपैष्यथेत्युप ऐष्यथा इति भूम्ना इति अब्रुवन्नेताभ्याञ्चितिभ्यामिति चिति उपायन्नित्युपायन्ने सः पञ्चतिथिकैति पञ्चतिथिकः समिति अपच्यतायः एव विद्वान् अग्निं चिनुते भूयान् एव भवति अभिधीमान् लोकान् जयति विदुः येन देवाः अथो इति एतासामेव देवतानां आयुज्यां गच्छति वयः वै अग्निः यते अग्निचिदित्यग्निचिदे पक्षिणः स्नीयादेतं येव अग्निम् अद्यात् आर्तिं येते ऋच्छेते संवत्सरमिति संवत्सरं व्रतं चरेते संवत्सरमिति संवत्सरं हे व्रतं न अतिथि पशुः वै एषः यत् अग्निः नस्ति खलु वै तं पशूयायेन पुरस्ताद् प्रत्यञ्चं उपचरतीत्युपचरति तस्मात् पश्चात् प्राण उपचर्य इत्युपाचर्यः आत्मनः हि गोसादी तेजःसि तेजः मे यच्छा पृथिवीं यच्छा पृथिव्यै महापाहि ज्योतिः असे ज्योतिः मे यच्छान्तरिक्षं यच्छान्तरिक्षात् महापाहि सुवः असि सुवः मे यच्छा दिवं यच्छा दिवः महापाहि इति आहायता वै मे लोकाः विधृता विधृताः यदेताः वदधातीत्युपदधाति येषां लोकानां विधृत्या इति स्वयम् आतृणाः वधायेत्युपधाय हिरण्येष्टका इति हिरण्या इष्टकाः उवेति दधाति मे वै लोकाः स्वयमातृण्णा इति स्वयम् आतृण्णाः ज्योतिः हिरण्यं यदि स्वयमातृण्णामिति स्वयम् आतृण्णाम् उपधायेत्युपधाय हिरण्येष्टका इति हिरण्या इष्टकाः उपदधातीत्युपदधाति मान् एव एताभिः लोकान् ज्योतिष्मतः कुरुते अथो इति एताभिः एव अस्मै मे लोकाः प्रीतिभान्ति याः ते अग्नेः सूर्ये रुचः उद्यत इत्यतो यतः दिवम् आतन्वन्तीत्यातन्वन्ति रश्मिभिरिति रश्मिभिः ताभिः सर्वभिरुचेतनयाः कथीयाः वः देवाः सूर्ये रुचः गोषु याः रुचः इन्द्राग्निरिन्द्राग्निः ताभिः रुजं नः दत्ता बृहस्पतेः रुजं नः देहि ब्राह्मणेषु राजस्विति राजासु नः कभिरुजं विश्वेषु मयि देहि रुजा रुजं द्वेधा वै अग्निं चिक्यानस्य यशः गच्छति अग्निं वाचिताम् ईजानं वाहायते यदाः आहुतिरित्याहुति जुहोति आत्मन्न एव यशः इन्द्रियं
धत्ते ईश्वरा वै एषः आर्तिम् आर्तोरित्या अर्थो यः चिन्वन् अधिक्रामतीत्यधिक्रामति तत् त्वाहायामि ब्रह्मणा वन्दमानः इति वारुण्या शान्तिः एव एषा अग्नेः आत्मनः हविष्कृत इति हविः कृतः वै एषः यः अग्ने चिनुते यथा वै हविः स्कन्दति एवं वै एषः स्कन्दति याग्नें चित्वा श्रियम् उपैतीत्युपयति मैत्रावरुण्येति मैत्रावरुण्या आमिक्षया यजेता मैत्रावरुणतामिति मैत्रावरुणता उपेति येति आत्मनः स्कन्दाय यः वै अग्ने ऋतुस्थामित्यर्धोस्थां वेद ऋतुः अस्मै कल्पमानः येति तिष्ठति संवत्सर इति संवत्सरः वै अग्निः ऋतुस्था इत्यर्धोः तस्यावधन्ताः शिरः ग्रीष्मः दक्षिणः पक्षः वृषाः पुच्छं शरत् उत्तर इत्युत्तरः पक्षः हेमन्तः मध्यं पूर्वपक्षा इति पूर्वपक्षाः चितयः परपक्षा इत्यपरपक्षाः पुरीषाम् अहोरात्राणि रात्राणि इष्टकाः येषा वै अग्निः ऋतुत्सा इत्यर्थोत्साह यः एव वेद ऋतुः अस्मै कल्पमानः येति प्रतीति एव तिष्ठति प्रजापतिरिति प्रजापतिः वै एतत् ज्येष्ठकाम इति ज्येष्ठकामहानीति अधत्ता ततः वै सः ज्येष्ठ्यम् अगच्छति यः एव विद्वान् अग्निं चिनुते ज्येष्ठ्यम् एव गच्छति यत् आकूतादित्याकूताते समदस्वदिति हृदा वा मनसः वा संहृतमिति चक्षुषा वा ताम् अनुप्रेतिः सुकृतस्येति लोकां यत्र ऋषयः प्रथमजा इति प्रथमाजाः ये पुराणाः एतं सधस्येति सधा सा परीदिते ददामि यम् आवहादित्याः सेवधिमिति सेवाधिं जातवेदा इति जातावेदाः अन्वागन्तेत्यनो यज्ञपतिरिति यज्ञापतिः वः अत्र तां स्मा जानीता परमे व्योमन्निधिवि ओमन्ने येनं परमे व्योमन्निधिवि ओमन्ने देवाः सधस्था इति सधासाः विदारूप अस्यायते आगच्छादित्याः गच्छादेवधिभिरिति पथिभिः देवयानैरिति देवायानैः इष्टापूर्ते इति इष्टापूर्ते गुणताते आविः अस्मै साम्प्रेति च वध्वम् अन्विति साम्प्रेति याता अग्नेः पथः देवयानानिति देवयानाने कृणध्वम् अस्मिन् सधस्थ इति सधासे अधीते विश्वे देवाः यजमानः चासीदता प्रस्तरेणेति प्रास्तरेण परीक्षणाः रुचा वेद्या च बर्हिषा रुचा इवां यज्ञां नः महादेवेषु गन्तवे यत् इष्टं यत् परादानमिति परादानं यत् दत्तं या च दक्षिणा तत् अग्निः वैश्वकर्मण इति वैश्वकर्मणः स्वादेवेषु नः दधते येन सहस्रं महसि येन अग्नेः सर्ववेदसमिति सर्वावेदसां तेन इमं यज्ञं नः वः सुवादेवेषु गन्तवे अग्नेः दक्षिणाः युक्ताः यज्ञं वहन्ति ऋत्विजः तेन इमं यज्ञं नः वः सुवादेवेषु गन्तवे येन अग्नेः सुकृत इति सुकृता पथामपोः धाराः
आनसुरिदिवि आनसुः तेनायिमां यज्ञां महामहासुवा देवेषु गन्धवे यत्र धाराः नवेदा इत्यनवा मधो घृतस्य छायाः तद् अग्निः वैश्वकर्मण इति वैश्वा कर्मणः सुवः देवेषु नः दधते याः ते अग्ने समिधैति यानि धामाया जातवेद इति जाता याः अर्चिः ये ते अग्ने मेणयः तेभिः आत्मानं जनेः प्रजानन्निति प्राजानन् उत्सन्नयज्ञेत्युत्सन्ना यज्ञः वै एषा यत् अग्निः किं वा आहायतस्य क्रियते किं वा नायते वै अध्वर्योः अग्नेः चिन्वन् अन्तरेतीत्यन्तः येति आत्मनः वै तद् अन्तः येति याः ते अग्नेः समिधैति धामा इति आहायेषा वै अग्नेः स्वयं चिदिरिति स्वयं चिदिः अग्निः एव तत् अग्निं चिनोति न अध्वर्योः आत्मनः तदस्रासाः प्रीतिचरन्तो अग्नयः इमं नः यज्ञं नयतो प्रजानन्निति प्राजानन् घृतं पिन्वन् अजरं सुवीरमिति सुवीरं ब्रह्मा समिति संमिते भवति आहुतीनामित्याहुतीनां स्वर्गाय स्वाहाय वै एषः लोकाया उपेति धीयते यत् कूर्मः चतस्रः आसाः अग्नयः इति आह दिशः एव एतेन प्रीति जानाति इमं नः यज्ञं नयतो प्रजानन्निति इति आह स्वर्गस्य सुवागस्य लोकस्याभिनीत्या इत्यभि ब्रह्मा समिति संविते भवति आहुतीनामित्याहुतीनामिति आह ब्रह्मणा वै देवाः लोकम् आयन् यत् ब्रह्मण्वत्येति ब्रह्मण् वत्या उपदधातीत्युपदधाति ब्रह्मणा एव तदेजमानः स्वर्गमिति सुभागं लोकं येति प्रजापतिरिति प्रजापतिः वै एषः यत् अग्निः तस्य प्रजा इति प्राजाः वसवः छन्दाकंसि रूपं सर्वाणि वर्णानि इष्टकानां कुर्यात् रूपेण एव प्रजामिति प्राजां पशोन् छन्दाकंसि अवेति रुन्धे अधो इति प्रजाभ्यः इति प्राजाभ्यः एव येन पशुभ्य इति पशुभ्यः छन्दोभ्यः छन्दः अवरुध्येत्यवरुध्य चिनुते मयि गृह्णामि अग्रे राजः पोषायास्पजास्वाजेति सुप्रजाः त्वया सुवीर्यायेति सुवीर्याय मयि प्रजामिति प्राजा मयि वर्चाः दधामि अरिष्टाः श्यामातनुवा सुवीरा इति सुवीराः याः नः अग्निः हृदय हृदयसो अन्तः अमर्त्यः मर्त्यान् अविवेशेत्याः विवेशतम् आत्मन् परिति गृह्णीमहे वयं मासः अस्मान् अवहायेत्यवहाय परिति यते अध्वर्योः आत्मन् अग्निम् अगृहीत्वा अग्निं चिनुयात् यः अस्य स्वः अग्निः तम् अभिति यजमानाय चिनुयात् अग्निं खलु वै वसवः अनुवेति तिष्ठन्ते अपक्रामुका इत्यपक्रामुकाः अस्मात् वसवः स्युः मयि गृह्णाति अग्ने अग्निम् इति आह आत्मन् एव स्वम् अग्निं दधाराण अस्मात् वसवः वेति क्रामन्ति ब्रह्मवाचन इति ब्रह्मवाचनः वदन्ति यत् मृदेश अवाच अग्नेः अनाद्यम् अतः मृदा च अद्भिर्यद्भिः च अग्निः दीयते इति यद्भिर्यद्भिः संयोति आभावै सर्वाः देवताः देवताभिः एव येनं समिति सजति यत् मृदा चिनोतीयं वै अग्निः वैश्वानरः अग्निना एव तद् अग्निं
शृणोति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् मृदा अद्भिरिच्यते च अग्निः चीयते अथ कस्मात् अग्निः उच्यते इति यत् छन्दोभिरिति छन्दः शृणोति अग्नयः वै छन्दाकंसि तस्मात् अग्निः उच्यते अथो इति यं वै अग्निः वैश्वानरः यत् मृदा शृणोति तस्मात् अग्निः उच्यते हिरण्येष्टका इति हिरण्या इष्टका वेति दधाति ज्योतिः वै हिरण्यं ज्योतिः एव अस्मिन् दधाति अथो इति तेजः वै हिरण्यं तेजः एव आत्मन्नसत्ते या वै अग्ने सर्वतो मुखमिति सर्वतः मुखमुच्यते सर्वासो प्रजास्ति प्राजासो अन्नम् अस्ति सर्वाः दिशः अभीति जगति गायत्रीं पुरस्ताद् उपेति धाति दृष्टभं दक्षिणतः जगतीं पश्चात् अनुष्टभमिच नोष्टभम् उत्तरतः पङ्क्तिं मध्ये एषः वै अग्निः सर्वतो मुख इति सर्वतः मुखः तं यः एव विद्वान् चिनुते सर्वासु प्रजास्ति प्राजासु अन्नम् अस्ति सर्वाः दिशः अभीति जगति अथो इति दिशि एव दिशं प्रेति वयति तस्मात् दिगे प्रोदेति प्रा उत प्रजापतिरिति प्रजापतिः प्रजापतिः अग्निम् असञ्जतासः अस्मादे सृष्टः प्राङ् प्रेति अद्रवते तस्मै अश्वहुं प्रतीति आस्यते सः दक्षिणायेति अवर्तत तस्मै वृष्टिं प्रतीति आस्यते सः प्रत्यङ्गयेति अवर्तत तस्मै ऋषभं प्रतीति आस्यते सः उदङ्गयेति अवर्तत तस्मै भस्तं प्रतीति आस्यते सः ऊर्ध्वः अद्रवते तस्मै पुरुषं प्रतीति
आस्यते यते पशुशीर्षानीति पशुशीर्षानि उपदधाति उपदधाति सर्वतः एवायेनोः अवरुध्येत्यवारुध्याचरुतेः एताः वै प्राणभृत इति प्राणाभृतः चक्षुष्मतीः इष्टकाः यते पशुशीर्षानीति पशुशीर्षानि यते पशुशीर्षानीति पशुशीर्षाणि उपदधातीत्युपदधाति ताभिः एव यजमानः अमुष्मिन् लोके प्रेति अनिति अथो इति ताभिः एव अस्मै इमे लोकाः प्रेति भान्ति मृदा अभिलिप्येत्यभिलिप्या उपेति दधाति मेध्यत्वायेति मेध्यात्वाय पशुः वै एषः यत् अग्निः अन्नं पशवः एषः खलु वै अग्निः यत् पशुशीर्षानीति पशुशीर्षाणि यं कामयेत कनीयः अस्य अन्नं स्यात् इति संतरामिति संतरां तस्य पशुशीर्षानीति पशुशीर्षाणि उपेति दध्याते कनीयः एव अस्य अन्नं भवति यं कामयेत समावत् अस्य अन्नं स्यात् इति मध्यतः तस्य उपेति दध्याते समावत् एव अस्य अन्नं भवति यं कामयेत भूयः अस्य अन्नं स्यात् इति अन्तेषु तस्य व्युदूह्येति उदूह्य उपेति दध्याते अन्ततः एव अस्मै अन्नम् अवेति रुन्धे भूयः अस्य अन्नं भवति काने दर्गिष्टाभ्यां मण्डूकाने जम्भेभिः आदकान् खादेन ऊर्जं सगं सूतेनेति सूतेनारण्यां जाम्बीलेनामृतं मत्स्येभिः शर्कराभिः अवकाभिः शर्करां सादेनेत्युत सादेन जिह्वाम् अवक्रन्देनेत्यवक्रन्देन तालुं सरस्वतीं जिह्वाग्रेणेति जिह्वा अग्रेण वाजं हनोभ्यामिति हनोभ्याम् अपः आस्तेन आदित्यान् श्मश्रुभिरिति श्मश्रुभिः वयाममित्युपायामम् अधरेण ओष्ठेन सते उत्तरेणेत्युत्तरेण अन्तरेण अनोकाशमित्यनोकाशं प्रकाशेनेति प्राकाशेन बाह्यं तनयित्रं निर्बाधेनेति निबाधेन सूर्याग्नि इति सूर्य अग्नि चक्षुर्भ्यामिति चक्षुः विद्युतामिति विद्युतो कनानकाभ्याम् असनिं मस्तिष्केन बलं मज्जभिरिति मज्जाभिः कूर्मान् सभैः अच्छलाभिः कपिञ्जलान् राम कुष्ठिकाभिः जवं जङ्घाभिः अगदं जानुभ्यामिति जानोभ्यां वीर्यं गुहाभ्यां भयं प्रचालाभ्यामिति प्राचालाभ्यां गुहा उपपक्षाभ्यामित्युपपक्षाभ्याम् अश्विनौ अगंसाभ्याम् अदितिं शीर्ष्णा निर्जाल्मकेनेति निजाल्मकेन शीर्ष्णा योक्त्रं गृध्राभिः युगम् आनतेनेत्यानतेन चित्तं मन्याभिः संक्रोशानिति संक्रोशाने प्राणैरिति प्राणैः प्रकाशेनेति प्रकाशेन त्वचं पराकाशेनेति पराकाशेन अन्तरां मशकाने केशैः इन्द्रं स्वपश्येति अपसावहेन बृहस्पतिं शकुनि सादेनेति शकुनि सादेन रथं मित्रावरुणाविति मित्रावरुणौ श्रोणीभ्यामिति श्रोणीभ्यामिन्द्राग्नि इति इन्द्र अग्नि खण्डाभ्याम् इन्द्र बृहस्पति इति इन्द्र बृहस्पति ओरुभ्यामित्योरुभ्याम् इन्द्र विष्णु इति इन्द्र विष्णु अष्टैवद्भ्यामित्यष्टैवद्भ्यां सवितारं पुच्छेन गन्धर्वान् सेवेन अप्सरसः मुष्काभ्यां पवमानं वायुना पवित्रं पौत्राभ्याम् आक्रमणमित्याक्रमणं सूराभ्यां प्रतिक्रमणमिति प्रतिक्रमणं पुष्टाभ्याम् इन्द्रस्य क्रोडः आदित्यै वाजस्यं दिशा तत्र वाजिमूताने हृदयोपसाभ्यामिति हृदय
औपसाभ्याम् अन्तरिक्षं पुरिददानभः उदर्येण इन्द्राणि प्लीन्हा वल्मीकान् क्लोम्ना गिरीन् प्रासिभिरिति प्रासिभिः समुद्रम् उदरेण वैश्वानरं भस्मना पूर्णः मनिष्ठो अन्धाहेरित्यन्धः अहे स्थूलगुदेति स्थूलगुदा सर्वान् गुदाभिः वृष्टिभिरिति वृष्टिभिदिवं वृष्टेन वसूना प्रथमा कीकसा रुद्राणां द्वितीया आदित्यानां तृतीया अंगिरसा चतुर्थी साध्यानां पंचमी विश्वेशा देवानां षष्ठी ओजः ग्रीवाभिः निर्दतिमिति अस्ताभिरित्यस्ताभिः इन्द्रं स्वपसेति सो अपसावहेन रुद्रस्य विचल इति विचलः स्कन्धा अहोरात्रयोरित्यः द्वितीयः अर्धमासमासानामित्यर्था मासानां तृतीयः मासा चतुर्थः ऋतूनां पंचमः संवत्सरस्येति संवत्सरस्य षष्टिः आनन्दमित्यानन्दं नन्दधुना कामं प्रत्यासाभ्यामिति प्रति आसाभ्याभयं सितिमभ्यामिति सितिमाभ्यां प्रशेषमिति प्रशासाभ्यामिति प्रशासाभ्यां सूर्याचन्द्रमसामिति सूर्याचन्द्रमसौ वृक्याभ्यां श्यामसबलामिति श्यामसबलौ मदस्नाभ्यां यष्टिमिति विवष्टिः रूपेण निमृक्तिमिति निमृक्तिम् अरूपेण अहहाकुशेन रात्रिं विवसा अपहायोषेण घृतम् वसेनास्यां वसया दूषीगाभिराजुनिः अश्रुभिरित्यश्रुभिः प्रश्वां दिवं रूपेण नक्षत्राणि प्रतिरूपेणेति प्रतिरूपेण पृथिवीं धर्मणा छविं शव्या उपाकृतायेत्युपाकृताय स्वाहा आलब्धायेत्यालब्धाय स्वाहा आहुताय स्वाहा अग्नेः पक्षतिः सरस्वत्यै निपक्षतिरिति निपक्षतिः इन्द्रमदा सोमस्य तृतीया अपां चतुर्थी ओषधीनां पंचमी संवत्सरस्येति संवत्सरस्य षष्ठी मरुतां सप्तमी बृहस्पतेः अष्टमी बृहस्पतेः अष्टमी मित्रस्य नवमी वरुणस्य दशमी इन्द्रस्य एकादशी विश्वेषां देवानां द्वादशी द्यावापृथिव्योरिति ఓం పరబ్రహ్మస్వరూపిణ్యై నమో నమః. చక్కని చుక్కగా ప్రత్యక్షమైనటువంటి అమ్మ పద్మావతమ్మ అదిగో తాము స్వయంగా తమ సగుణ సాకార సచ్చిదానంద స్వరూపాన్ని స్వర్ణ సింహాసనం మీద చక్కగా పద్మాసన స్థితురాలై ప్రకాశిస్తున్నటువంటి మాత అని కీర్తించబడుతూ సాంకేతిక రూపంలో ఇక్కడ మాంగళ్య రూపంలో ప్రత్యక్షమై క్షీరాభిషేకాది అభిషేక విశేషాలను స్వీకరిస్తున్నారు. అమ్మా పద్మాసనస్థితే దేవి పరబ్రహ్మస్వరూపిణీ పరమేశి జగన్మాతః మహాలక్ష్మి నమోస్తుతే. శ్వేతాంబరధరే దేవి నానాలంకారభూషితే జగస్థితే జగన్మాతః మహాలక్ష్మి నమోస్తుతే. చక్కగా అన్ని విధాలైనటువంటి ఉపచార విశేషాలను లక్ష్మీనారాయణులుగా స్వీకరించినటువంటి దంపతులు ఇరువురు దంపతులుగా చక్కగా శాస్త్ర మర్యాదానుసారం మారుతూ అమ్మవారి యొక్క అనుగ్రహాన్ని అందుకోవడానికి సన్నద్ధమైనటువంటి భక్తులు అనేక స్థలాల నుంచి దూరాల నుంచి అనేక గోత్రాలు నామధేయాలతో నక్షత్రాలతో ప్రకాశిస్తున్నటువంటి వారు అందరూ కూడా అక్కడ చేరి అమ్మవారి ఎదురుగుండా భక్త సంకల్పపూర్వకంగా అమ్మవారిని ప్రార్థించగా ఇదిగో
స్వామివారు అమ్మవారి యొక్క అనుగ్రహాన్ని స్వయంగా అందిస్తూ తన హృదయస్థమైనటువంటి నాయిక ఆ మహాలక్ష్మిని చక్కగా తాను స్వయంగా 12 సంవత్సరాల తపఫలితంగా తాను సాధించుకున్నటువంటి విశేషాన్ని తలుచుకుంటూ చిరునవ్వులు చిందిస్తున్నారా అన్నట్లుగా స్వామి ఆ మాతృమూర్తి అయినటువంటి చక్కని సౌందర్యవతి అయినటువంటి ఆ పద్మావతి మాతకు అనేక విధాలైనటువంటి ఉపచారాలు కైంకర్యపరులు పాంచరాత్ర ఆగమ విశేషాన్ని అనుసరించి నిర్వహిస్తూ ఉండగా అనేక రకాలైన అలంకారాలతో పుష్పాది విశేషాలతో ఆరాధనలను చేసినటువంటి వారై ఆనంద కర్పూర నీరాజనాలతో అలంకరించి అదిగో మాంగళ్యధారణ చేస్తున్నారు స్వామి. పద్మావతీ రమణ గోవింద. శోభమాన కళ్యాణ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. గక్కనను మంగళాష్టకములు చదువరో
పెండ్లికి నీ కంకణదారములను కట్టరో ఇద్దరికిని సుంకుల పెండ్లి పీట కూర్చుండ పెట్టరో కంకణదారములను కట్టరో ఇద్దరికిని సుంకుల పెండ్లి పీట కూర్చుండ పెట్టరో లంకె శ్రీ వెంకటేశ్వర నీలో మంగను లంకె శ్రీ వెంకటేశ్వర నీలో మంగను దీవించి అంకెల పాన్పు మీద అమరించరో అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని అదే శ్రీ వెంకటపతి
प्राचीनवकं समिति प्राचीनावकं संकरोति देव मनुष्या देवा मनुष्याः दिशा वीति भजन्ता प्राचीं देवाः दक्षिणा पितरः प्रतीचीं मनुष्याः प्रतीचीं रुद्राः यदे प्राचीनवकं समिति प्राचीनावकं संकरोति देवलोकमिति देवालोकं येपादते गजमानः वर्तते इत्युपावर्तते परीति सकति अन्तर्हित इत्यन्तः हितः हि देवलोक इति देवालोकः मनुष्यलोकादिति मनुष्यलोकात् न अस्मात् लोकात् स्वेतव्यमिति सोयेतव्यम् इव इति आहुः कः हि तद्वेद यदि अमुष्मिन् लोके अस्ति वा न वा इति दिक्षु अधिकाशादे करोति उभयोः लोकयोः अभिजित्य इत्यभिजित्यै केशस्मस्विति केशस्मश्रु भवतेः नखानि नीति कन्दते मृता वै एषा त्वक् अमेध्या यते केशस्मस्विति केशस्मश्रु मृताम् एव त्वजम् अमेध्याम् अपहत्येत्यपहत्य यज्ञयः भूत्वा मेधम् उपेति येति यः दीक्षते अंगिरसः स्वर्गमिति सुवहागं लोकं यन्तः अप्सित्य पुरुषो दीक्षा तपसि इति दीक्षा तपसि प्रेति अवेशयन् अप्सित्य पुरुषो स्नाति साक्षादिति साक्षात् एव दीक्षा तपसि इति दीक्षा तपसि अवेति रन्धे तीर्थे स्नाति तीर्थे हि ते तां प्रेति अवेशयन् तीर्थे स्नाति तीर्थ एव समानानां भवति अपास्नाति अन्तर्तः एव मेध्यः भवति वाससा दीक्षयति सौम्यं वै क्षोमं देवतया सोमं येषः देवतामुपेति येति यः दीक्षते सोमस्य तनोः अशीतनवं मेः पाहि इति आह स्वाम् एव देवतामुपेति येति अथो इति आधिरमित्याधिरम् एव एताप्येति शास्ते अग्नेः दोषाधानमिति दोषा आधानं वायोः वातपानमिति वातपानं पितॄणां ओषधीनां प्रघाता इति प्राघाताः आदित्यानां प्राचीनदान इति प्राचीनदानः विश्वेषां देवानाम् ओतः नक्षत्राणां प्रतीकाशाः तते वै एतते सर्वदेवत्यमिति सर्वादेवत्यं यते वासः यते वाससा दीक्षयति सर्वाभिः एव येनं देवताभिः दीक्षयति बहिः प्राण इति बहिः प्राणः वै मनुष्यः तस्य असनं प्राण इति प्राणः अस्नाति स प्राणगिति सा प्राणः एव दीक्षिते आशिता भवति यावान् एव अस्य प्राण इति प्राणः तेन सह मेधम् उपेति येति गतं देवानां मस्तो पितॄणां निष्पक्वमिति निःपक्वं मनुष्याणां तत् वै पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा అవతరించినావా భూమిలో
నమో